हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। यस्ते मन्यो विधद्वज्रसायकसः ओजः पुष्यति विश्वमानुषक् साह्यामदा समार्यन्त्वया आयुजा सहस्कृतेन सहसा सहस्वता मन्युरिन्द्रो मन्युरेव सा देवो मन्युर्होता वरुणो जातवेदाः मन्युं विशा ईळते मानुषीर्याः पाहिनो मन्यो तपासा सजोषाः अभीहि मन्यो तव सस्तवीयान् तपासा युजा विजाहि शत्रून् अमित्रः वृत्रः दस्युः च विश्वावसोऽज्ञाभारात्वन्नाः त्वं हि मन्यो अभिभूत्योजा स्वयम्भूर्भामो अभिमातिषाहः विश्वचर्षणिः सहोरैः सह आवानस्मास्पोजः प्रदानासुधेहि अभागः सन्नपपरे एतो अस्मि तव क्रत्वा आतविषस्य प्रचेतः तन्त्वा आमन्यो अक्रतुर्जिहीळाहं स्वतनूर्बालदेया आयमेहि अयं ते अस्म्युपमेह्यर्वाङ्गप्रातिचीनः साहुरे विश्वधायः मन्यो वज्रिन्नभिमामावावृत्स्वहना आवदस्यूङ्ऋतवोऽध्यापेः अभिप्रेहि दक्षिणतो भावा मेधा वृत्राणि जङ्घना बभूरि जुहोमि ते धरुणं मध्वो अग्रामुभा ऊपांसु प्राथमा पीबावा त्वया आमन्यो सरथामारुजन्तो हर्षामाणासो धृषिता मारुत्वः तिग्मेषाव आयुधा संशिशाना अभिप्रयन्तु नरो अग्निरूपाः अग्निरीव मन्यो त्विषितः साहस्वसेनानीर्नः सहुरे हूतये एधि हत्वा यशत्रून् विभाजस्व वेद ओजो मिमा नो विमृधो अनुदस्व सहस्वमन्यो अभिमातिमस्मे रुजन् मृणन् प्रामृणन् प्रेहि शत्रून् उग्रन्ते पाजो नन्वारुरुध्रे वशीवशं नयस एकजत्वम् एको बहूनामासि मन्यवीडितो विशं विशं युधये संशीषाधि अकृत्तरुक्त्वया आयुजा वयं द्युमन्तं घोषं विजयाय कृण्महे विजयषकृदिन्द्राय नवभ्रवो ओस्माकं मन्यो अधिपाभावेह प्रियं ते नाम सहुरे गृणीमसि विद्मातमुत्संयत आबभूथ आभूत्या सहजा वज्रसायकसहो बिभर्ष्य विभूतमुत्तारम् क्रत्वा नो मन्यो सह मेद्येधिमहाधनस्य पुरुहूतसंसृजि संसृष्टं धनमुभयं समाकृतमस्मभ्यं दत्तां वरुणश्च मन्युः भियं दधा अनाहृदयेषु शत्रावः पराजितासो अपनिलायन्ताम्।